मधुपर्कं महादेवी मध्वाद्यै परिकल्पितं मया निवेदितं भक्त्या प्रियाणा परमेश्वरी एष मधुपर्कं ह्रीं नवपत्रिकावासिन्यै दुर्गायै नमः। पुनरास्मर्यम् ॐ उच्छिष्टमप्यशुचिर्वा यस्या स्मरणमात्रतः शुद्धिमाप्रतितस्यै ते पुनरास्मनीयकम् इदं पुनरास्मनीयकम् ॐ ह्रीं नवपत्रिकावासिन्यै दुर्गायै नमः। गन्धतैलम् ॐ श्रीहं गृहाण स्नेहेन लोकानामितकारिणी सर्वलोकेषु शुद्धात्वं ददामि स्नेहोत्तमम् इदं गन्धतैलम् ॐ ह्रीं नवपत्रिकावासिन्यै दुर्गायै नमः। स्नानीयम् इदं सुशीतलं वारि स्वच्छं शुद्धं मनोहरं स्नानार्थं प्रयच्छामि गृहाण परमेश्वरी इदं स्नानार्थकम् ॐ ह्रीं नवपत्रिकावासिन्यै दुर्गायै नमः। सोपविधवस्त्रम् ॐ तन्तु सन्तान सन्नद्धं रञ्जितं रञ्जितं रागवस्तुना महादेवी भवप्रीतिं वाशस्ते परिधीयताम् ॐ ह्रीं इमानि सोपवितवस्त्राणि नवपत्रिकावासिन्यै दुर्गायै नमः। आभरणम् ॐ दिव्यरत्नसमायुक्ता वह्निभानुः समप्रभागात्राणि शोभयिष्यन्ति अलङ्कारा सुरेश्वरी इदं आभरणम् ॐ ह्रीं नवपत्रिकावासिन्यै दुर्गायै नमः। शङ्खाभरणम् ॐ शङ्खोऽयं विविधैश्चित्रं करयोर्भूषणं तव दीयते च मया भक्त्या गृहाण परमेश्वरी इदं शङ्खाभरणम् ॐ ह्रीं नवपत्रिकावासिन्यै दुर्गायै नमः। सिन्दूरम् ॐ शिरोर्भूषण सिन्दूरं ॐ शिरोर्भूषण सिन्दूरं भर्तुरायु विवर्धनं सर्वरत्नाधिकं दिव्यं सिन्दूरं प्रतिगृह्यताम् इदं सिन्दूरम् ॐ ह्रीं नवपत्रिकावासिन्यै दुर्गायै नमः। नेत्राञ्जनम् अमञ्जनं परमं रम्यं नेत्रयोर्भूषणं महद्गृहाण वरदे देवी प्रसीद वरवर्णिनि इदं नेत्राञ्जनम् ॐ ह्रीं नवपत्रिकावासिन्यै दुर्गायै नमः। अलक्तम् ॐ पादयोशोभनं दिव्यम् अलक्तं सुमनोहरं मया निवेदितं भक्त्या स्थानं देहि पदाम्बुजे इदमलक्तम् ॐ ह्रीं नवपत्रिकावासिन्यै दुर्गायै नमः। उपभूषणानि ॐ इमानि